महागणपति देवताभ्यो नमः मंगलनीराजनं दर्शयामि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम श्रीमन्महागणपति देवताभ्यो नमः इति मंगलनीराजनं दर्शयामि ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् हिरण्यवात्रं मदो पूर्णं ददाति मदव्योदाने एकदब्रह्मणमपहरति एकदैवानिदमाना आयुष्तेजो ददाति महागणपति देवताभ्यो नमः मङ्गलनीरां दर्शयामि नीराजनाट्ये मन्त्रपुष्पाणि समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापकर्माणां पापात्मा पापसम्भवः त्राहि मां कृपया देव शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेवं शरणं मम तस्मात् कर्णभावेन रक्ष रक्षो विनायक महागणपति देवताभ्यो नमः आत्मप्रदक्षिणानमस्कारां समर्पयामि यस्य स्यात्मोक्तात्मक पूजां क्रियादिषु नून्यं सम्पूर्णतां याति सद्यो वन्दे समस्तं मन्त्रहीनं क्रियाहीनं भक्तिहीनं करादिव यत् पूजितं मया देव परिपूर्णं तदस्तु मे अनया ध्यानमावाहनादि षोडशोपचारपूजाविधानेन भगवान् सर्वात्मिका सर्वं श्रीमन्महागणपति देवता सुप्रीता सुप्रसन्ना भवन्तो अस्य यजमानस्य ये ये कार्येषु निर्विघ्नमात्रस्तु विद्याकाले ये ये कार्येषु निर्विघ्नमात्रस्तु श्रीमन्महागणपति देवता कृपाणाक्षप्राप्तस्तु श्रीमन्महागणपति प्रसादसरता गृह्णामि तरंगा श्रीमन्महासरस्वती देवता पूजां श्रेष्ठे ओम श्रीमन्महासरस्वती देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि ओम प्रणव देवी सरस्वती वाधे वीरवादिनीवती श्रीनामानि प्रियवतो प्रणव देवी सरस्वती वाधे वीरवादिनीवती श्रीनामानि प्रियवतो प्रणव देवी सरस्वती वाधे वीरवादिनीवती श्रीनामानि प्रियवतो ओम अदने देवरत्मादित्योः पुनः प्राणविहनो देशभोगं जोपसेमा सूर्यामुत्तरन्तामनवदे मृयानस्पति अमृतं वै प्राण अमृतमापः प्राणानेवादात्तान्मुपक्वैते स्थिरो भव समुखो भव सुप्रसन्नो भव स्थिरातं करो श्रीमन्महासरस्वती देवताभ्यो नमः आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि इति शुद्धोदकस्नानं करिष्ये ॐ आपो विष्टामयो भवः दानभूष्ये दधातनः महेरणाय कृते योगस्य परमोदः तस्य भाजे देनः विशतेरिव मातरः तस्माः तरङ्गमामवादिक्षजाय विदा आपोधनेदातरः श्रीमन्महासरस्वती देवताभ्यो नमः इति आवाहनं च शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानाङ्गा अरः इति पञ्चामृतस्नानं करिष्ये ॐ आप्यायस्पदमेदते विश्वदस्योमाश्रियं पमावायस्सङ्गते इति क्षीरेणास्मयामि तदिक्षान्नो अकारितं जिष्णोरस्पत्यवादिनः सुरभिनोपकारतो प्राणहायामुचितायतो दत्तास्मयामि शुक्रमदिष्टो धीरधीरेजो धीरेमोवस्यनोत्मनः वर्तित्रेण पवित्रेण वसोऽस्मभिः आद्येनास्मयामि मधुवादासायते मधुक्षरन्ति नमः माद्वीकीर्णासं भोजनीः मधुनक्तानुरोचति मधुमत्पात्मकं मधुच्छोरस्रपिता मधुमानो वनस्पतिर्मधुमापुष्मस्तसूर्यः माद्वेङ्गवोपवन्तनः मधुनास्मयामि ॐ साधुत्वस्मादित्याय जन्मने स्वादरिद्राय भवमेतु नाम्ने स्वादरिद्राय वरुणाय वायवे बृहस्पते मधुमागुम्भराभ्यः स्वादुदकेन स्मयामि ॐ तास्कक्षरावतो तत्कक्षराणागुं शक्करत्वं वज्रो वै शक्कराः पशुरज्ञं तत्कक्षराविरज्ञं परिविनोति चक्रया स्मयामि ॐ या परमेत्या अमला अपुष्पाय स्यापुष्मिनीः बृहस्पतिप्रसूता तानो मुञ्चत्व